श्रीहयग्रीवस्तोत्रम्। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। ज्ञानानन्दमयम् देवम् निर्मलस्फटिकाकृतिम् आधारम् सर्वविद्यानाम् हयग्रीवमुपास्महे। ज्ञानानन्दमयम् देवम् निर्मलस्फटिकाकृतिम् आधारम् सर्वविद्यानाम् हयग्रीवमुपास्महे। स्वतः सिद्धम् शुद्धस्फटिकमणिभूभृत्प्रतिभटम् सुदासद्रीचीभिर्द्युतिभिरवदातत्रिभुवनम् अनन्तैस्त्रय्यन्तैरनुविहितहेषाहलहलम् हताशेषावद्यम् हयवदनमीडीमहिमहः। समाहारः साम्नाम् प्रतिपदमृचाम् धामयजुषा लयः प्रत्यूहानाम् लहरिविदतिर्बोधजलदेः। कथादर्पक्षुभ्यत्कथककुलकोलाहलभवम् हरद्वन्तर्ध्वान्तम् हयवदनहेषाहलहलः। प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जनश्रीरपूर्वा वक्त्री वेदान् भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः। विशुद्धविज्ञानघनस्वरूपम् विज्ञानविश्राणनबद्धदीक्षम् दयानिधिम् देहभृताम् शरण्यम् देवम् हयग्रीवमहम् प्रपद्ये। अपौरुषेयैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारा स्तुवन्नहम् मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः। दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः। मन्दो भविष्यन्नियतम् विरिञ्चः वाचाम् निधे वञ्चितभागधेयः। दैत्यापनीताम् दययैव भूयोऽपि।